జై శ్రీకృష్ణ. శ్రీకృష్ణ కర్ణామృతం. అంగనామంగనామంతరే మాధవో మాధవం మాధవం చాంతరేణాంగనా ఇత్తమాకల్పితే మండలే మధ్యగః సంజగౌ వేణునా దేవకీ నందనః కేకికేకాదృతానేకపङ्केरुहा लीनहंसावलीहृद्यता हृद्यता कंसवंशाटवीदाः दावानलः संजगौ वेणुना देवकी नन्दनः क्वापि वीणाभिराराविणा कम्पितः क्वापि वीणाभिरा किङ्किणी नर्तितः क्वापि वीणाभिरामन्तरं गापितः संजगौ वेणुना देवकी नन्दनः चारुचन्द्रावलीलोचनैश्चुम्भितो गोपगोवृन्दगोपालिका वल्लभः वल्लभी वृन्दवृन्दारकः कामुकः संजगौ वेणुना देवकी नन्दनः मौलिमालामिलन्मत्तभृङ्गीलता भीतभीतप्रिया विभ्रमालिङ्गितः स्रस्तगोपीकुचा भोगसम्मेलितः संजगौ वेणुना देवकी नन्दनः चारुचामीकराभासभामा विभुर्वैजयन्ती लता वासितोरस्थलः नन्दवृन्दावने वासिता मध्यगः संजगौ वेणुना देवकी नन्दनः बालिका ताळिका ताललीलालया सङ्गसन्दर्शितभ्रूलता विभ्रमः गोपिका गीतदत्तावधानस्वयं संजगौ वेणुना देवकी नन्दनः पारिजातं समुद्धृत्य राधावरो रोपयामास भामगृह्य स्याङ्खणे सीतसीते वटे यामुनिये तटे संजगौ वेणुना देवकी नन्दनः. जय श्रीकृष्ण.